नमः शिवाय। श्री शिवाय नमस्तुभ्यं। शीतकंठाय रुद्राय स्वाहाकाराय ते नमः। अरूपाय स्वरूपाय विश्वरूपाय ते नमः। शिवाय नीलकंठाय चिताभस्मांगधारिणे नित्य नील शिखंडाय श्रीकंठाय नमो नमः। सर्वप्रणतदेहाय संयम प्रणताय च महादेवाय सर्वाय सर्वाचित्पदाय च त्वं ब्रह्मा सर्वदेवानां रुद्राय नीललोहितः आत्मा च सर्वभूतानां सांख्ये पुरुष उच्यसे। पर्वतानां सुमेरुस्त्वं नक्षत्राणां च चन्द्रमा ऋषीणां च वसिष्ठस्त्वं देवानां व्यासस्तथा ओंकारः सर्वदेवानां त्राता भव महेश्वरः। त्वं च लोकहितार्थाय भूतानि परिचिंससि। महेश्वर महाभाग शुभाशुभ निरीक्षकः आप्यायस्मानि देवेश कृतान्वे वचनं तव। रूपकोटिसहस्रेषु रूपकोटिशतेषु ते अन्तं गन्तुं च शक्याः स्म। देवदेव नमोस्तु।